ॐ श्री गणेशाय नमः। अथ श्री गणेशाष्टोत्तरशतनाम स्तोत्रम्। काश्यां तु बहवो विघ्ना काशीवासवियोजका तच्छान्त्यर्थं दुण्ढिराजः पूजनीयः प्रयत्नतः। अष्टोत्तरशतैर्दिव्यैर्गणेश्यैव नामभिः कर्तव्यमतियत्नेन नौ दुर्वाङ्कुरार्पणाम् हिरण्यमयतनुं शुद्धां सर्वार्तिहरमव्ययाम् वरदं गणपं ध्यात्वा पूजा कार्या प्रयत्नतः। ऋषिर्विघ्नेशः इत्यादि नाम्ना सर्वेश्वरः शिवः। देवता विघ्नराजोऽत्र छन्दो अनुष्टुप् शुभप्रदाम् सर्वप्रत्यूहशमनं फलं शक्तिः सुधात्मिका। कीलकं गणनाथस्य पूजा कार्येति कामदा। विघ्नेशो विश्ववदनो विश्वचक्षुर्जगत्पतिः। हिरण्यरूपः सर्वात्मा ज्ञानरूपो जगन्मयः। ऊर्ध्वरेता महाबाहुर्मेयोऽमितविक्रमः। वेदो वेद्यो महाकायो विद्यानिधिर्नामयः। सर्वज्ञः सर्वगः शान्तो गजास्यो विगज्वरः। विश्वमूर्तिर्मेयात्मा विश्वाधारः सनातनः। सामगानप्रियो मन्त्री सत्त्वाधारासुराधिपः। समस्तसाक्षिर्निर्द्वन्द्वो निर्लिप्तो मोघविक्रमः। नियतो निर्मलः पुण्यः कामदः कान्तिदः कविः। कामरूपी कामवेषु कमलाक्षा कलाधरः। सुमुखः सर्मदः शुद्धो मूषकाधिशवाहनः। दीर्घतुण्डधरः श्रीमान् नन्तो मोहवर्जितः। वक्रतुण्डः शूर्पकर्णः पवनः पावनो वरः। योगीशो योगविद्याङ्घ्रि रूमासूनुर्घापः। एकदन्तो महाग्रीवः शरण्यः सिद्धिसेवितः। सिद्धिदः करुणासिन्धुर्भगवान् भव्यविग्रहः। विकटः कपिलो दुण्ढिर् उग्रो भीमो हरः शुभः। गणाध्यक्षो गणाराध्यो गणेशो गणनायकः। ज्योतिस्वरूपो भूतात्मा धूम्रकेतुरनाकुलः। कुमारगुरुरानन्दो हेरम्बो वेदसंस्तुतः। नागोपवीती दुर्धर्षु बालदुर्वाङ्कुरप्रियः। बालचन्द्रो विश्वधामा शिवपुत्रो विनायकः। लीलावलम्बितवपुः पूर्णः परमसुन्दरः। विद्यान्धकारमार्ताण्डो विघ्नारण्यदवानलः। सिन्दूरवदनो नित्यो विष्णुः प्रमथपूजितः। शरण्यदिव्यपादाब्जो भक्तमन्दारभूरुहः। रत्नसिंहासनोऽसीनो मणिकुण्डलमण्डितः। भक्तकल्याणदोमेय कल्याणगुणसंश्रयः। एतानि दिव्यनामानि गणेशस्य महात्मनः पठनीयानि यत्नेन सर्वदा सर्वदेहिभिः। नाम्नामेकैकमेतेषां सर्वसिद्धिप्रदायकाम्। सर्वविघ्नेश नाम्नां तु फलं वक्तुं न शक्यते। एकैकमेव तन्नाम दिव्यां च मत्वा मुनीश्वराः। प्रत्यूहमात्ररहितास्तिष्ठन्ति शिवपूजका। दुर्वायुगमानि सङ्गृह्य नूतनान्याति यत्नतः। पूजनीयो गणाध्यक्षो नाम्नामेकैकसङ्ख्यया। नभस्य शुक्लपक्षस्य चतुर्थ्यां विधिपूर्वकाम् वक्रतुण्डे च कुण्डे तु स्नानं कृत्वा प्रयत्नतः वक्रतुण्डेशमाराध्यं सर्वाभीष्टप्रदायकां ध्यायेद्धहरं शुद्धां काञ्चनाभमनामयाम्। ततः पूजा यथा शास्त्रं कृत्वा दूर्वाङ्कुरैर्नवै पूजा कार्या विशेषेण नामोच्चारणपूर्वकाम्। ततश्च मोदकैर्दिव्यैः सुगन्धैः घृतपाचितैः नैवेद्यं कल्पयेदिष्टं गणेशाय शुभावहम्। अन्यैश्च परमान्नाद्यैः भक्ष्यैर्भोज्यैर्मनोहरैः तोषणीयः प्रयत्नेन वक्रतुण्डो विनायकः। प्रदक्षिणनमस्कारा दिव्यतन्नाम सङ्ख्यया कर्तव्यानियतां शुद्धैर्मौनव्रतपरायणैः। ततः सन्तर्प्य विविधैश्चैवान् ब्राह्मणसत्तमान् पुनरभ्यस्य विघ्नेश मिमं मन्त्रमुदीरयेत्। वक्रतुण्डसुराराध्य सूर्यकोटिसमप्रभा निर्विघ्नेनैव सततं काशीवासं प्रयच्छ मे इति सम्प्रार्थ्य विधिवत् पूजां कृत्वा पुनर्मुदा नमस्कृत्वा प्रसाद्यैनां गच्छेद्दुण्डिविनायकाम्। दुण्डिराजार्चनं सम्यक् कर्तव्यं विधिपूर्वकाम्। तत्रैव च विशेषेण पूजां कृत्वा ततः पराम् पूजनीया प्रयत्नेन सर्वदा मोदकप्रिया शिवप्रीतिकरा नित्यां शुद्धा पञ्चविनायका क्षिप्रसिद्धिप्रदां क्षिप्रा गणेशां सुरवन्दिताम् सम्पूज्य पूर्ववत् सम्यक् गच्छेदासा विनायकाम्। आसा विनायकं सम्यक् पूजयित्वा ततः परम् अर्कविघ्नेश्वरः सम्यक् पूजनीया प्रयत्नतः। काश्यां तु बहवो विघ्ना काशीवासवियोजका तच्छान्त्यर्थं दुण्डिराजः पूजनीयः प्रयत्नतः। अष्टोत्तरशतैर्दिव्यैर्गणेश्यैव नामभिः कर्तव्यमतियत्नेन नौ दुर्वाङ्कुरार्पणाम्। हिरण्यमयतनुं शुद्धां सर्वार्तिहरमव्ययाम् वरदं गणपं ध्यात्वा पूजा कार्या प्रयत्नतः। ऋषिर्विघ्नेशः इत्यादि नाम्ना सर्वेश्वरः शिवः। देवता विघ्नराजोऽत्र छन्दो अनुष्टुप् शुभप्रदाम्। सर्वप्रत्यूहशमनं फलं शक्तिः सुधात्मिका। कीलकं गणनाथस्य पूजा कार्येति कामदा। विघ्नेशो विश्ववदनो विश्वचक्षुर्जगत्पतिः। हिरण्यरूपः सर्वात्मा ज्ञानरूपो जगन्मयः। ऊर्ध्वरेता महाबाहुर्मेयोऽमितविक्रमः। वेदो वेद्यो महाकायो विद्यानिधिर्नामयः। सर्वज्ञः सर्वगः शान्तो गजास्यो विगज्वरः। विश्वमूर्तिर्मेयात्मा विश्वाधारः सनातनः। सामगानप्रियो मन्त्री सत्त्वाधारासुराधिपः। समस्तसाक्षिर्निर्द्वन्द्वो निर्लिप्तो मोघविक्रमः। नियतो निर्मलः पुण्यः कामदः कान्तिदः कविः। कामरूपी कामवेषु। कमलाक्षा कलाधरः। सुमुखः सर्मदः शुद्धो मूषकाधिशवाहनः। दीर्घतुण्डधरः श्रीमान् नन्तो मोहवर्जितः। वक्रतुण्डः शूर्पकर्णः पवनः पावनो वरः। योगीशो योगविद्याङ्घ्रि रूमासूनुर्घापः। एकदन्तो महाग्रीवः शरण्यः सिद्धिसेवितः। सिद्धिदः करुणासिन्धुर्भगवान् भव्यविग्रहः। विकटः कपिलो दुण्ढिर् उग्रो भीमो हरः शुभः। गणाध्यक्षो गणाराध्यो गणेशो गणनायकः। ज्योतिस्वरूपो भूतात्मा धूम्रकेतुरनाकुलः। कुमारगुरुरानन्दो हेरम्बो वेदसंस्तुतः। नागोपवीति दुर्धर्षु बालदुर्वाङ्कुरप्रियः। बालचन्द्रो विश्वधामा शिवपुत्रो विनायकः। लीलावलम्बितवपुः पूर्णः परमसुन्दरः। विद्यान्धकारमार्तण्डो विघ्नारण्यदवानलः। सिन्दूरवदनो नित्यो विष्णुः प्रमथपूजितः। शरण्यदिव्यपादाब्जो भक्तमन्दारभूरुहः। रत्नसिंहासनोऽसीनो मणिकुण्डलमण्डितः। भक्तकल्याणदोमेय कल्याणगुणसंश्रयः। एतानि दिव्यनामानि गणेशस्य महात्मनः पठनीयानि यत्नेन सर्वदा सर्वदेहिभिः। नाम्नामेकैकमेतेषां सर्वसिद्धिप्रदायकाम्। सर्वविघ्नेश नाम्नां तु फलं वक्तुं न शक्यते। एकैकमेव तन्नाम दिव्यां च वक्त्वा मुनीश्वराः प्रत्यूहमात्ररहितास्तिष्ठन्ति शिवपूजका। दुर्वायुगमानि सङ्गृह्य नूतनान्याति यत्नतः। पूजनीयो गणाध्यक्षो नाम्नामेकैकसङ्ख्यया। नभस्य शुक्लपक्षस्य चतुर्थ्यां विधिपूर्वकाम् वक्रतुण्डेश कुण्डे तु स्नानं कृत्वा प्रयत्नतः। वक्रतुण्डेशमाराध्यं सर्वाभीष्टप्रदायकां ध्यायेद्धहरं शुद्धां काञ्चनाभमनामयाम्। ततः पूजा यथा शास्त्रं कृत्वा दुर्वाङ्कुरैर्नवै। पूजा कार्या विशेषेण नामोच्चारणपूर्वकाम्। ततश्च मोदकैर्दिव्यैः सुगन्धैः घृतपाचितैः नैवेद्यं कल्पयेदिष्टं गणेशाय शुभावहम्। अन्यैश्च परमान्नाद्यैः भक्ष्यैर्भोज्यैर्मनोहरैः तोषणीयः प्रयत्नेन वक्रतुण्डो विनायकः। प्रदक्षिणनमस्कारा दिव्यतन्नाम सङ्ख्यया कर्तव्यानियतां शुद्धैर्मौनव्रतपरायणैः। ततः सन्तर्प्य विविधैश्चैवान् ब्राह्मणसत्तमान् पुनरभ्यस्य विघ्नेश मिमं मन्त्रमुदीरयेत्। वक्रतुण्डसुराराध्या सूर्यकोटिसमप्रभा निर्विघ्नेनैव सततं काशीवासं प्रयच्छ मे। इति सम्प्रार्थ्य विधिवत् पूजां कृत्वा पुनर्मुदा नमस्कृत्वा प्रसाद्यैनां गच्छेद्दुण्डिविनायकाम्। दुण्डिराजार्चनं सम्यक् कर्तव्यं विधिपूर्वकाम्। तत्रैव च विशेषेण पूजां कृत्वा ततः पराम् पूजनीया प्रयत्नेन सर्वदा मोदकप्रिया। शिवप्रीतिकरा नित्यां शुद्धा पञ्चविनायका। क्षिप्रसिद्धिप्रदां क्षिप्रा गणेशां सुरवन्दितां सम्पूज्य पूर्ववत् सम्यक् गच्छेदाशा विनायकम्। आशा विनायकं सम्यक् पूजयित्वा ततः परम् अर्कविघ्नेश्वरः सम्यक् पूजनीया प्रयत्नतः। काश्यां तु बहवो विघ्ना काशीवासवियोजका तच्छान्त्यर्थं दुण्ढिराजः पूजनीयः प्रयत्नतः। अष्टोत्तरशतैर्दिव्यैर्गणेश्यैव नामभिः कर्तव्यमतियत्नेन नौ दुर्वाङ्कुरार्पणाम् हिरण्यमयतनुं शुद्धां सर्वार्तिहरमव्ययाम् वरदं गणपं ध्यात्वा पूजा कार्या प्रयत्नतः। ऋषिर्विघ्नेशः इत्यादि नाम्ना सर्वेश्वरः शिवः। देवता विघ्नराजोऽत्र छन्दो अनुष्टुप् शुभप्रदाम् सर्वप्रत्यूहशमनं फलं शक्तिः सुधात्मिका। कीलकं गणनाथस्य पूजा कार्येति कामदा। विघ्नेशो विश्ववदनो विश्वचक्षुर्जगत्पतिः। हिरण्यरूपः सर्वात्मा ज्ञानरूपो जगन्मयः। ऊर्ध्वरेता महाबाहुर्मेयोऽमितविक्रमः। वेदो वेद्यो महाकायो विद्यानिधिर्नामयः। सर्वज्ञः सर्वगः शान्तो गजास्यो विगज्वरः। विश्वमूर्तिर्मेयात्मा विश्वाधारः सनातनः। सामगानप्रियो मन्त्री सत्त्वाधारासुराधिपः। समस्तसाक्षिर्निर्द्वन्द्वो निर्लिप्तो मोघविक्रमः। नियतो निर्मलः पुण्यः कामदः कान्तिदः कविः। कामरूपी कामवेषु कमलाक्षा कलाधरः। सुमुखः सर्मदः शुद्धो मूषकाधिशवाहनः। दीर्घतुण्डधरः श्रीमान् नन्तो मोहवर्जितः। वक्रतुण्डः शूर्पकर्णः पवनः पावनो वरः। योगीशो योगविद्याङ्घ्रि रूमासूनुर्घापः। एकदन्तो महाग्रीवः शरण्यः सिद्धिसेवितः। सिद्धिदः करुणासिन्धुर्भगवान् भव्यविग्रहः। विकटः कपिलो दुण्ढिर् उग्रो भीमो हरः शुभः। गणाध्यक्षो गणाराध्यो गणेशो गणनायकः। ज्योतिस्वरूपो भूतात्मा धूम्रकेतुरनाकुलः। कुमारगुरुरानन्दो हेरम्बो वेदसंस्तुतः। नागोपवीति दुर्धर्षु बालदुर्वाङ्कुरप्रियः। बालचन्द्रो विश्वधामा शिवपुत्रो विनायकः। लीलावलम्बितवपुः पूर्णः परमसुन्दरः। विद्यान्धकारमार्तण्डो विघ्नारण्यदवानलः। सिन्दूरवदनो नित्यो विष्णुः प्रमथपूजितः। शरण्यदिव्यपादाब्जो भक्तमन्दारभूरुहः। रत्नसिंहासनोऽसीनो मणिकुण्डलमण्डितः। भक्तकल्याणदोमेय कल्याणगुणसंश्रयः। एतानि दिव्यनामानि गणेशस्य महात्मनः पठनीयानि यत्नेन सर्वदा सर्वदेहिभिः। नाम्नामेकैकमेतेषां सर्वसिद्धिप्रदायकाम् सर्वविघ्नेश नाम्नां तु। फलं वक्तुं न शक्यते। एकैकमेव तन्नाम दिव्यं च वक्त्वा मुनीश्वराः प्रत्यूहमात्ररहितास्तिष्ठन्ति शिवपूजका। पूर्वायुगमानि सङ्गृह्य नूतनान्याति यत्नतः पूजनीयो गणाध्यक्षो नाम्नामेकैकसङ्ख्यया। नभस्य शुक्लपक्षस्य चतुर्थ्यां विधिपूर्वकां वक्रतुण्डेश कुण्डे तु स्नानं कृत्वा प्रयत्नतः वक्रतुण्डेशमाराध्यं सर्वाभीष्टप्रदायकां ध्यायेद्धहरं शुद्धां काञ्चनाभमनामयाम्। ततः पूजा यथा शास्त्रं कृत्वा दूर्वाङ्कुरैर्नवै पूजा कार्या विशेषेण नामोच्चारणपूर्वकाम्। ततश्च मोदकैर्दिव्यैः सुगन्धैः घृतपाचितैः नैवेद्यं कल्पयेदिष्टां गणेशाय शुभावहाम्। अन्यैश्च परमान्नाद्यैः भक्ष्यैर्भोज्यैर्मनोहरैः तोषणीयः प्रयत्नेन वक्रतुण्डो विनायकः। प्रदक्षिणनमस्कारा दिव्यतन्नाम सङ्ख्यया कर्तव्यानियतां शुद्धैर्मौनव्रतपरायणैः। ततः सन्तर्प्य विविधैच्छैवान् ब्राह्मणसत्तमान् पुनरभ्यस्य विघ्नेश मिमं मन्त्रमुदीरयेत्। वक्रतुण्डसुराराध्य सूर्यकोटिसमप्रभा निर्विघ्नेनैव सततं काशीवासं प्रयच्छ मे। इति सम्प्रार्थ्य विधिवत् पूजां कृत्वा पुनर्मुदा नमस्कृत्वा प्रसाद्यैनां गच्छेद्दुण्डिविनायकाम्। दुण्डिराजार्चनं सम्यक् कर्तव्यं विधिपूर्वकाम्। तत्रैव च विशेषेण पूजां कृत्वा ततः पराम् पूजनीया प्रयत्नेन सर्वदा मोदकप्रिया शिवप्रीतिकरा नित्यां शुद्धा पञ्चविनायका। क्षिप्रसिद्धिप्रदां क्षिप्रा गणेशां सुरवन्दितां सम्पूज्य पूर्ववत् सम्यक् गच्छेदासा विनायकाम्। आसा विनायकं सम्यक् पूजयित्वा ततः पराम् अर्कविघ्नेश्वरः सम्यक् पूजनीया प्रयत्नतः। काश्यां तु बहवो विघ्ना काशीवासवियोजका तच्छान्त्यर्थं दुण्डिराजः पूजनीयः प्रयत्नतः। अष्टोत्तरशतैर्दिव्यैर्गणेश्यैव नामभिः कर्तव्यमतियत्नेन नौ दूर्वाङ्कुरार्पणाम्। हिरण्यमयतनुं शुद्धां सर्वार्तिहरमव्ययाम् वरदं गणपं ध्यात्वा पूजा कार्या प्रयत्नतः। ऋषिर्विघ्नेशः इत्यादि नाम्ना सर्वेश्वरः शिवः। देवता विघ्नराजोऽत्र छन्दो अनुष्टुप् शुभप्रदाम्। सर्वप्रत्यूहशमनं फलं शक्तिः सुधात्मिका। कीलकं गणनाथस्य पूजा कार्येति कामदा। विघ्नेशो विश्ववदनो विश्वचक्षुर्जगत्पतिः। हिरण्यरूपः सर्वात्मा ज्ञानरूपो जगन्मयः। ऊर्ध्वरेता महाबाहुर्मेयोऽमितविक्रमः। वेदो वेद्यो महाकायो विद्यानिधिर्नामयः। सर्वज्ञः सर्वगः शान्तो गजास्यो विगज्वरः। विश्वमूर्तिर्मेयात्मा विश्वाधारः सनातनः। सामगानप्रियो मन्त्री सत्त्वाधारासुराधिपः। समस्तसाक्षिर्निर्द्वन्द्वो निर्लिप्तो मोघविक्रमः। नियतो निर्मलः पुण्यः कामदः कान्तिदः कविः। कामरूपी कामवेषु कमलाक्षा कलाधरः। सुमुखः सर्मदः शुद्धो मूषकाधिशवाहनः। दीर्घतुण्डधरः श्रीमान् नन्तो मोहवर्जितः। वक्रतुण्डः शूर्पकर्णः पवनः पावनो वरः। योगीशो योगविद्याङ्घ्रि रूमासूनुर्घापः। एकदन्तो महाग्रीवः शरण्यः सिद्धिसेवितः। सिद्धिदः करुणासिन्धुर्भगवान् भव्यविग्रहः। विकटः कपिलो दुण्ढिर् उग्रो भीमो हरः शुभः। गणाध्यक्षो गणाराध्यो गणेशो गणनायकः। ज्योतिस्वरूपो भूतात्मा धूम्रकेतुरनाकुलः। कुमारगुरुरानन्दो हेरम्बो वेदसंस्तुतः। नागोपवीति दुर्धर्षु बालदुर्वाङ्कुरप्रियः। बालचन्द्रो विश्वधामा शिवपुत्रो विनायकः। लीलावलम्बितवपुः पूर्णः परमसुन्दरः। विद्यान्धकारमार्तण्डो विघ्नारण्यदवानलः। सिन्दूरवदनो नित्यो विष्णुः प्रमथपूजितः। शरण्यदिव्यपादाब्जो भक्तमन्दारभूरुहः। रत्नसिंहासनोऽसीनो मणिकुण्डलमण्डितः। भक्तकल्याणदोमेय कल्याणगुणसंश्रयः। एतानि दिव्यनामानि गणेशस्य महात्मनः पठनीयानि यत्नेन सर्वदा सर्वदेहिभिः। नाम्नामेकैकमेतेषां सर्वसिद्धिप्रदायकाम्। सर्वविघ्नेश नाम्नां तु फलं वक्तुं न शक्यते। एकैकमेव तन्नाम दिव्यां च वक्त्वा मुनीश्वराः प्रत्यूहमात्ररहितास्तिष्ठन्ति शिवपूजका। पूर्वायुगमानि सङ्गृह्य नूतनान्याति यत्नतः। पूजनीयो गणाध्यक्षो नाम्नामेकैकसङ्ख्यया। नभस्य शुक्लपक्षस्य चतुर्थ्यां विधिपूर्वकाम् वक्रतुण्डेश कुण्डे तु स्नानं कृत्वा प्रयत्नतः। वक्रतुण्डेशमाराध्यं सर्वाभीष्टप्रदायकां ध्यायेद्धहरं शुद्धां काञ्चनाभमनामयाम्। ततः पूजा यथा शास्त्रं कृत्वा दुर्वाङ्कुरेर्नवै। पूजा कार्या विशेषेण नामोच्चारणपूर्वकाम्। ततश्च मोदकैर्दिव्यैः सुगन्धैः घृतपाचितैः नैवेद्यं कल्पयेदिष्टं गणेशाय शुभावहम्। अन्यैश्च परमान्नाद्यै भक्ष्यैर्भोज्यैर्मनोहरैः तोषणीयः प्रयत्नेन वक्रतुण्डो विनायकः। प्रदक्षिणनमस्कारा दिव्यतन्नाम सङ्ख्यया कर्तव्यानियतां शुद्धैर्मौनव्रतपरायणैः। ततः सन्तर्प्य विविधैच्छैवान् ब्राह्मणसत्तमान् पुनरभ्यस्य विघ्नेश मिमं मन्त्रमुदीरयेत्। वक्रतुण्डसुराराध्या सूर्यकोटिसमप्रभा निर्विघ्नेनैव सततं काशीवासं प्रयच्छ मे। इति सम्प्रार्थ्य विधिवत् पूजां कृत्वा पुनर्मुदा। नमस्कृत्वा प्रसाद्यैनां गच्छेद्दुण्डिविनायकाम्। दुण्डिराजार्चनं सम्यक् कर्तव्यं विधिपूर्वकाम्। तत्रैव च विशेषेण पूजां कृत्वा ततः पराम्। पूजनीया प्रयत्नेन सर्वदा मोदकप्रिया। शिवप्रीतिकरा नित्यां शुद्धा पञ्चविनायका। क्षिप्रसिद्धिप्रदां क्षिप्रा गणेशां सुरवन्दिताम्। सम्पूज्य पूर्ववत् सम्यक् गच्छेदासा विनायकाम्। आसा विनायकं सम्यक् पूजयित्वा ततः परम्। अर्कविघ्नेश्वरः सम्यक् पूजनीया प्रयत्नतः। काश्यां तु बहवो विघ्ना काशीवासवियोजका। तच्छान्त्यर्थं दुण्डिराजः पूजनीयः प्रयत्नतः। अष्टोत्तरशतैर्दिव्यैर्गणेश्यैव नामभिः। कर्तव्यमतियत्नेन नौ दुर्वाङ्कुरार्पणाम्। हिरण्यमयतनुं शुद्धां सर्वार्तिहरमव्ययाम्। वरदं गणपं ध्यात्वा पूजा कार्या प्रयत्नतः। ऋषिर्विघ्नेशः इत्यादि नाम्ना सर्वेश्वरः शिवः। देवता विघ्नराजोऽत्र छन्दो अनुष्टुप् शुभप्रदाम्। सर्वप्रत्यूहशमनं फलं शक्तिः सुधात्मिका। कीलकं गणनाथस्य पूजा कार्येति कामदा। विघ्नेशो विश्ववदनो विश्वचक्षुर्जगत्पतिः। हिरण्यरूपः सर्वात्मा ज्ञानरूपो जगन्मयः। ऊर्ध्वरेता महाबाहुर्वेयोमितविक्रमः। वेदो वेद्यो महाकायो विद्यानिधिर्नामयः। सर्वज्ञः सर्वगः शान्तो गजास्यो विगज्वरः। विश्वमूर्तिर्मेयात्मा विश्वाधारः सनातनः। सामगानप्रियो मन्त्री सत्त्वाधारासुराधिपः। समस्तसाक्षिर्निर्द्वन्द्वो निर्लिप्तो मोघविक्रमः। नियतो निर्मलः पुण्यः कामदः कान्तिदः कविः। कामरूपी कामवेषु कमलाक्षा कलाधरः। सुमुखः सर्मदः शुद्धो मूषकाधिशवाहनः। दीर्घतुण्डधरः श्रीमान् नन्तो मोहवर्जितः। वक्रतुण्डः शूर्पकर्णः पवनः पावनो वरः। योगीशो योगविद्याङ्घ्रि रूमासूनुर्घापः। एकदन्तो महाग्रीवः शरण्यः सिद्धिसेवितः। सिद्धिदः करुणासिन्धुर्भगवान् भव्यविग्रहः। विकटः कपिलो दुण्डिर् उग्रो भीमो हरः शुभः। गणाध्यक्षो गणाराध्यो गणेशो गणनायकः। ज्योतिस्वरूपो भूतात्मा धूम्रकेतुरनाकुलः। कुमारगुरुरानन्दो हेरम्बो वेदसंस्तुतः। नागोपवीति दुर्धर्षु बालदुर्वाङ्कुरप्रियः। बालचन्द्रो विश्वधामा शिवपुत्रो विनायकः। लीलावलम्बितवपुः पूर्णः परमसुन्दरः। विद्यान्धकारमार्तण्डो विघ्नारण्यदवानलः। सिन्दूरवदनो नित्यो विष्णुः प्रमथपूजितः। शरण्यदिव्यपादाब्जो भक्तमन्दारभूरुहः। रत्नसिंहासनोऽसीनो मणिकुण्डलमण्डितः। भक्तकल्याणदोमेय। कल्याणगुणसंश्रयः। एतानि दिव्यनामानि गणेशस्य महात्मनः पठनीयानि यत्नेन सर्वदा सर्वदेहिभिः। नाम्नामेकैकमेतेषां सर्वसिद्धिप्रदायकाम् सर्वविघ्नेश नाम्नां तु फलं वक्तुं न शक्यते। एकैकमेव तन्नाम दिव्यां च वक्त्वा मुनीश्वराः प्रत्यूहमात्ररहितास्तिष्ठन्ति शिवपूजका। पूर्वायुगमानि सङ्गृह्य नूतनान्याति यत्नतः पूजनीयो गणाध्यक्षो नाम्नामेकैकसङ्ख्यया। नभस्य शुक्लपक्षस्य चतुर्थ्यां विधिपूर्वकां वक्रतुण्डेश कुण्डे तु स्नानं कृत्वा प्रयत्नतः वक्रतुण्डेशमाराध्यं सर्वाभीष्टप्रदायकां ध्यायेद्धहरं शुद्धां काञ्चनाभमनामयां। ततः पूजा यथा शास्त्रं कृत्वा दूर्वाङ्कुरैर्नवै पूजा कार्या विशेषेण नामोच्चारणपूर्वकां। ततश्च मोदकैर्दिव्यैः सुगन्धैर्घृतपाचितैः नैवेद्यं कल्पयेदिष्टं गणेशाय शुभावहम्। अन्यैश्च परमान्नाद्यैः भक्ष्यैर्भोज्यैर्मनोहरैः तोषणीयः प्रयत्नेन वक्रतुण्डो विनायकः। प्रदक्षिणनमस्कारा दिव्यतन्नाम सङ्ख्यया कर्तव्यानियतां शुद्धैर्मौनव्रतपरायणैः। ततः सन्तर्प्य विविधैश्चैवान् ब्राह्मणसत्तमान् पुनरभ्यस्य विघ्नेश मिमं मन्त्रमुदीरयेत्। वक्रतुण्डसुराराध्य सूर्यकोटिसमप्रभा निर्विघ्नेनैव सततं काशीवासं प्रयच्छ मे इति सम्प्रार्थ्य विधिवत् पूजां कृत्वा पुनर्मुदा नमस्कृत्वा प्रसाद्यैनां गच्छेद्दुण्डिविनायकाम्। दुण्डिराजार्चनं सम्यक् कर्तव्यं विधिपूर्वकाम् तत्रैव च विशेषेण पूजां कृत्वा ततः पराम् पूजनीया प्रयत्नेन सर्वदा मोदकप्रिया शिवप्रीतिकरा नित्यां शुद्धा पञ्चविनायका। क्षिप्रसिद्धिप्रदां क्षिप्रा गणेशां सुरवन्दितां सम्पूज्य पूर्ववत् सम्यक् गच्छेदासा विनायकाम्। आसा विनायकं सम्यक् पूजयित्वा ततः परम् अर्कविघ्नेश्वरः सम्यक् पूजनीया प्रयत्नतः। काश्यां तु बहवो विघ्ना काशीवासवियोजका तच्छान्त्यर्थं दुण्डिराजः पूजनीयः प्रयत्नतः। अष्टोत्तरशतैर्दिव्यैर्गणेश्यैव नामभिः कर्तव्यमतियत्नेन नौ दूर्वाङ्कुरार्पणाम्। हिरण्यमयतनुं शुद्धां सर्वार्तिहरमव्ययाम् वरदं गणपं ध्यात्वा पूजा कार्या प्रयत्नतः। ऋषिर्विघ्नेशः इत्यादि नाम्ना सर्वेश्वरः शिवः। देवता विघ्नराजोऽत्र छन्दो अनुष्टुप् शुभप्रदाम् सर्वप्रत्यूहशमनं फलं शक्तिः सुधात्मिका। कीलकं गणनाथस्य पूजा कार्येति कामदा। विघ्नेशो विश्ववदनो विश्वचक्षुर्जगत्पतिः। हिरण्यरूपः सर्वात्मा ज्ञानरूपो जगन्मयः। ऊर्ध्वरेता महाबाहुर्मेयो मितविक्रमः। वेदो वेद्यो महाकायो विद्यानिधिर्नामयः। सर्वज्ञः सर्वगः शान्तो गजास्यो विगज्वरः। विश्वमूर्तिर्मेयात्मा विश्वाधारः सनातनः। सामगानप्रियो मन्त्री सत्त्वाधारा सुराधिपः। समस्तसाक्षिर्निर्द्वन्द्वो निर्लिप्तो मोघविक्रमः। नियतो निर्मलः पुण्यः कामदः कान्तिदः कविः। कामरूपी कामवेषु कमलाक्षा कलाधरः। सुमुखः सर्मदः शुद्धो मूषकाधिशवाहनः। दीर्घतुण्डधरः श्रीमान् नन्तो मोहवर्जितः। वक्रतुण्डः शूर्पकर्णः पवनः पावनो वरः। योगीशो योगविद्याङ्घ्रि रूमासूनुर्घापः। एकदन्तो महाग्रीवः शरण्यः सिद्धिसेवितः। सिद्धिदः करुणासिन्धुर्भगवान् भव्यविग्रहः। विकटः कपिलो दुण्ढिर् उग्रो भीमो हरः शुभः। गणाध्यक्षो गणाराध्यो गणेशो गणनायकः। ज्योतिस्वरूपो भूतात्मा धूम्रकेतुरनाकुलः। कुमारगुरुरानन्दो हेरम्बो वेदसंस्तुतः। नागोपवीति दुर्धर्षु बालदुर्वाङ्कुरप्रियः। बालचन्द्रो विश्वधामा शिवपुत्रो विनायकः। लीलावलम्बितवपुः पूर्णः परमसुन्दरः। विद्यान्धकारमार्तण्डो विघ्नारण्यदवानलः। सिन्दूरवदनो नित्यो विष्णुः प्रमथपूजितः। शरण्यदिव्यपादाब्जो भक्तमन्दारभूरुहः। रत्नसिंहासनोऽसीनो मणिकुण्डलमण्डितः। भक्तकल्याणदोमेय कल्याणगुणसंश्रयः। एतानि दिव्यनामानि गणेशस्य महात्मनः पठनीयानि यत्नेन सर्वदा सर्वदेहिभिः। नाम्नामेकैकमेतेषां सर्वसिद्धिप्रदायकाम्। सर्वविघ्नेश नाम्नां तु फलं वक्तुं न शक्यते। एकैकमेव तन्नाम दिव्यां च मत्वा मुनीश्वराः प्रत्यूहमात्ररहितास्तिष्ठन्ति शिवपूजका। पूर्वायुगमानि सङ्गृह्य नूतनान्याति यत्नतः। पूजनीयो गणाध्यक्षो नाम्नामेकैकसङ्ख्यया। नभस्य शुक्लपक्षस्य चतुर्थ्यां विधिपूर्वकाम् वक्रतुण्डेशकुण्डे तु स्नानं कृत्वा प्रयत्नतः। वक्रतुण्डेशमाराध्यं सर्वाभीष्टप्रदायकाम् ध्यायेद्धहरं शुद्धां काञ्चनाभमनामयाम्। ततः पूजा यथा शास्त्रं कृत्वा दूर्वाङ्कुरैर्नवै। पूजा कार्या विशेषेण नामोच्चारणपूर्वकाम्। ततश्च मोदकैर्दिव्यैः सुगन्धैः घृतपाचितैः नैवेद्यं कल्पयेदिष्टं गणेशाय शुभावहम्। अन्यैश्च परमान्नाद्यैः भक्ष्यैर्भोज्यैर्मनोहरैः तोषणीयः प्रयत्नेन वक्रतुण्डो विनायकः। प्रदक्षिणनमस्कारा दिव्यतन्नाम सङ्ख्यया कर्तव्यानियतां शुद्धैर्मौनव्रतपरायणैः। ततः सन्तर्प्य विविधैक्षैवान् ब्राह्मणसप्तमान्। पुनरभ्यश्च विघ्नेश मिमं मन्त्रमुदीरयेत्। वक्रतुण्डसुराराध्या सूर्यकोटिसमप्रभा निर्विघ्नेनैव सततं काशीवासं प्रयच्छ मे। इति सम्प्रार्थ्य विधिवत् पूजां कृत्वा पुनर्मुदा नमस्कृत्वा प्रसाद्यैनां गच्छेद्दुण्डिविनायकाम्। दुण्डिराजार्चनं सम्यक् कर्तव्यं विधिपूर्वकाम्। तत्रैव च विशेषेण पूजां कृत्वा ततः पराम् पूजनीया प्रयत्नेन सर्वदा मोदकप्रिया शिवप्रीतिकरा नित्यां शुद्धा पञ्चविनायका क्षिप्रसिद्धिप्रदां क्षिप्रा गणेशां सुरवन्दिताम् सम्पूज्य पूर्ववत् सम्यक् गच्छेदासा विनायकाम्। आसा विनायकं सम्यक् पूजयित्वा ततः परम् अर्कविघ्नेश्वरः सम्यक् पूजनीया प्रयत्नतः। काश्यां तु बहवो विघ्ना काशीवासवियोजका तच्छान्त्यर्थं दुण्डिराजः पूजनीयः प्रयत्नतः। अष्टोत्तरशतैर्दिव्यैर्गणेश्यैव नामभिः कर्तव्यमतियत्नेन नौ दुर्वाङ्कुरार्पणाम् हिरण्यमयतनुं शुद्धां सर्वार्तिहरमव्ययाम् वरदं गणपं ध्यात्वा पूजा कार्या प्रयत्नतः। ऋषिर्विघ्नेशः इत्यादि नाम्ना सर्वेश्वरः शिवः। देवता विघ्नराजोऽत्र छन्दो अनुष्टुप् शुभप्रदाम् सर्वप्रत्यूहशमनं फलं शक्तिः सुधात्मिका कीलकं गणनाथस्य पूजा कार्येति कामदा। विघ्नेशो विश्ववदनो विश्वचक्षुर्जगत्पतिः हिरण्यरूपः सर्वात्मा ज्ञानरूपो जगन्मयः। ऊर्ध्वरेता महाबाहुर्मेयोऽमितविक्रमः वेदो वेद्यो महाकायो विद्यानिधिर्नामयः। सर्वज्ञः सर्वगः शान्तो गजास्यो विगज्वरः। विश्वमूर्तिर्मेयात्मा विश्वाधारः सनातनः। सामगानप्रियो मन्त्री सत्त्वाधारासुराधिपः। समस्तसाक्षिर्निर्द्वन्द्वो निर्लिप्तो मोघविक्रमः। नियतो निर्मलः पुण्यः कामदः कान्तिदः कविः। कामरूपी कामवेषु कमलाक्षा कलाधरः। सुमुखः सर्मदः शुद्धो मूषकाधिशवाहनः। दीर्घतुण्डधरः श्रीमान् नन्तो मोहवर्जितः। वक्रतुण्डः शूर्पकर्णः पवनः पावनो वरः। योगीशो योगविद्याङ्घ्रि रूमासूनुर्घापः। एकदन्तो महाग्रीवः शरण्यः सिद्धिसेवितः। सिद्धिदः करुणासिन्धुर्भगवान् भव्यविग्रहः। विकटः कपिलो दुण्डिर् उग्रो भीमो हरः शुभः। गणाध्यक्षो गणाराध्यो गणेशो गणनायकः। ज्योतिस्वरूपो भूतात्मा धूम्रकेतुरनाकुलः। कुमारगुरुरानन्दो हेरम्बो वेदसंस्तुतः। नागोपवीति दुर्धर्षु बालदुर्वाङ्कुरप्रियः। बालचन्द्रो विश्वधामा शिवपुत्रो विनायकः। लीलावलम्बितवपुः पूर्णः परमसुन्दरः। विद्यान्धकारमार्तण्डो विघ्नारण्यदवानलः। सिन्दूरवदनो नित्यो विष्णुः प्रमथपूजितः। शरण्यदिव्यपादाब्जो भक्तमन्दारभूरुहः। रत्नसिंहासनोऽसीनो मणिकुण्डलमण्डितः। भक्तकल्याणदौमेय कल्याणगुणसंश्रयः। एतानि दिव्यनामानि गणेशस्य महात्मनः पठनीयानि यत्नेन सर्वदा सर्वदेहिभिः। नाम्नामेकैकमेतेषां सर्वसिद्धिप्रदायकाम् सर्वविघ्नेश नाम्नां तु फलं वक्तुं न शक्यते। एकैकमेव तन्नाम दिव्यां च वक्त्वा मुनीश्वराः प्रत्यूहमात्ररहितास्तिष्ठन्ति शिवपूजका। पूर्वायुगमानि सङ्गृह्य नूतनान्याति यत्नतः पूजनीयो गणाध्यक्षो नाम्नामेकैकसङ्ख्यया। नभस्य शुक्लपक्षस्य चतुर्थ्यां विधिपूर्वकाम् वक्रतुण्डेश कुण्डे तु स्नानं कृत्वा प्रयत्नतः वक्रतुण्डेशमाराध्यं सर्वाभीष्टप्रदायकाम् ध्यायेद्धहरं शुद्धां काञ्चनाभमनामयाम्। ततः पूजा यथा शास्त्रं कृत्वा दूर्वाङ्कुरैर्नवै पूजा कार्या विशेषेण नामोच्चारणपूर्वकाम्। ततश्च मोदकैर्दिव्यैः सुगन्धैः घृतपाचितैः नैवेद्यं कल्पयेदिष्टं गणेशाय शुभावहम्। अन्यैश्च परमान्नाद्यैः भक्ष्यैर्भोज्यैर्मनोहरैः तोषणीयः प्रयत्नेन वक्रतुण्डो विनायकः। प्रदक्षिणनमस्कारा दिव्यतन्नाम सङ्ख्यया कर्तव्या शुद्धैर्मौनव्रतपरायणैः। ततः सन्तर्प्य विविधैश्चैवान् ब्राह्मणसत्तमान् पुनरभ्यस्य विघ्नेश मिमं मन्त्रमुदीरयेत्। वक्रतुण्डसुराराध्या सूर्यकोटिसमप्रभा निर्विघ्नेनैव सततं काशीवासं प्रयच्छ मे। इति सम्प्रार्थ्य विधिवत् पूजां कृत्वा पुनर्मुदा नमस्कृत्वा प्रसाद्यैनां गच्छेद्दुण्डिविनायकाम्। दुण्डिराजार्चनं सम्यक् कर्तव्यं विधिपूर्वकाम्। तत्रैव च विशेषेण पूजां कृत्वा ततः पराम् पूजनीया प्रयत्नेन सर्वदा मोदकप्रिया शिवप्रीतिकरा नित्यां शुद्धा पञ्चविनायका। क्षिप्रसिद्धिप्रदां क्षिप्रा गणेशां सुरवन्दिताम् सम्पूज्य पूर्ववत् सम्यक् गच्छेदासा विनायकाम्। आसा विनायकं सम्यक् पूजयित्वा ततः परम् अर्कविघ्नेश्वरः सम्यक् पूजनीया प्रयत्नतः।